श्री स्वामी समर्थ श्री सूक्त संस्कृतमध्ये। हरि ओम। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्यमयी लक्ष्मीं जातवेदम् आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वा रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवी उपहवये शिर्मादेवी जुषतां कासुस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रा प्रभासा यशसा ज्वलन्ती श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरण्यं प्रपद्ये अलक्ष्मीर्मे नश्यता त्वां वृणे आदित्यवर्णे तपसोदि जातु वनस्पतिस्तौ रुषता बिल्वः तस्य फलानि तपसानुगन्तु मायान्तरायाञ्च बाह्या अलक्ष्मी उपेतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृद्धि ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अबोधिं समृद्धि च सर्वनिर्णयात् मे गृहात् गन्धध्वारां दुराधर्षा निष्टपुष्टा करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियम् मनसा काममाकुतिं वाचां सत्यं श्रीमहि पशुरां रूपमन्नस्य मयि श्रेयतां यशा कर्दमेन प्रजाभूता मयि सम्भवकर्दं श्रियं वासय मे कूले मातरं पद्ममालिनीम् अपासृजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासय मे कूले आद्रां या करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्या हिरण्यमयी लक्ष्मी जातवेदम् आवह आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदम् आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्यश्वान् विन्देयं पुरुषानहं या शुचिया प्रयुतो भूत्वा जुह्या दाज्यमन्वहं सूक्तं पञ्चदर्शं च श्रीकामा सततं जपेत् फलश्रुति पद्मानने पद्म उरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी यौन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनमे लभता देवी सर्वकामा च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयि सन्निधत्सव पुत्रं पौत्रं धनं धान्यं हस्यश्वादिगवैरथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वर्णं धेन अस्तु मे वैनतेयं सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तजपेत् सरसीजनीलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करिप्रसीदमह्यं विष्णुपत्नीं क्षमादेवी माधवीं माधवप्रियां लक्ष्मीं प्रियसखी देवी नमामि चितवल्लभां महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वम् आयुष्यमा आरोग्यमा विधात शोभमानं महीयते धान्यं धनं पशुबहुपुत्रलाभं शतसंवत्सरदीर्घामायुः इति श्रीसूक्तं सम्पूर्णम्। श्री स्वामी समर्थ।